मदन आदुरचेदसः अन्वहं मदनातुरचेदसोऽन्वहं भवद अङ्घ्रिद्वय दास्यकाम्यया भवदङ्घ्रिद्वय दास्यकाम्यया यमुनातटसीम्नि सैकतीं तरल अक्ष्यः गिरिजां सम आर्चिजन् तरलाक्ष्यो गिरिजां समार्चिजन् मदनातुरचेदसोऽन्वहं भवदङ्घ्रिद्वयदास्यकाम्यया यमुनातटसीम्नि सैकते तरलाक्ष्यो गिरिजां समार्चिजन्। तव नाम कदा रताः समं तव नाम कदा रता समं सुदृशः प्रातः उभागताः नदीं सुदृशप्रातरुभागता नदीम् उपहारशतैः अपूजयन् दैदः नन्दसुतः भवेद् इति उपहारशतैरपूजयन् दैदो नन्दसुतो भवेद् इति। तव नाम कदा रता समं सुदृशप्रातरुभागता नदीम् उपहारशतैरपूजयन् दैदो नन्दसुतो भवेदिति। इति मासम् उपाहितव्रताः तरल अक्षीः अभिवीक्ष्यताः भवान्। इति मासमुपाहितव्रता तरलाक्षीरभिवीक्ष्यता भवान्। करुणामृदुलः नदीतटं करुणामृदुलो नदीतटं समयासीद् तद् अनुग्रह इच्छया तदनुग्रहेच्छया समयासीद् तद् अनुग्रहेच्छया। इति मासमुपाहितव्रता तरलाक्षीरभिवीक्ष्यता भवान्। करुणामृदुलो नदीतटं समयासीत् तदनुग्रहेच्छया। नियमावसितौ निज अम्बरं निजाम्बरं तटसीमनि अवमुच्य ताः तथा तटसीमन्यवमुच्यतास्तथा यमुनाजल गेलन आकुलाः यमुनाजलगेलनाकुलाः पुरतः त्वाम् अवलोक्य लज्जिताः पुरतस्त्वामवलोक्य लज्जिताः। नियमावसितौ निजाम्बरं तटसीमन्यवमुच्यतास्तदा यमुनाजलगेलनाकुला पुरतस्त्वामवलोक्य लज्जिता। प्रभया नमित आननासु अधो नमिदाननास्वधो वनिदासु अम्बरजालम् अन्तिके वनिदास्वम्बरजालमन्तिके निहितं परिगृह्य भूरुहः भूरुहो विडबं त्वं तरसा तरसाधिरूढवान् प्रभया नमिदाननास्वधो वनिदास्वम्बरजालमन्दिके निहितं परिगृह्य भूरुहो विडबं त्वं तरसाधिरूढवान्। इह तावद् उपेत्य नीयतां वसनं वह सुदृशः सुदृशो यदायदम्। इति नर्म
मृदुस्मिते त्वयि ब्रुवति व्यामुमुखे वधूजनैः इह तावदुपेत्यनीयतां वसनं वा सुदृशो यदा यदम् इति नर्म मृदुस्मिते त्वयि ब्रुवति व्यामुमुखे वधूजनैः अयि जीव चिरं किशोर नः तव दासीः अवशीकरोषि किं दासीरवशीकरोषि किं प्रदिशा अम्बरम् अम्बुजेक्षणे अम्बुजेक्षण इति प्रदिशाम्बर अम्बुजेक्षणे इति प्रदिशाम्बरमम्बुजेक्षणे इति उदित त्वं स्मितम् एव दत्तवान् स्मितमेव दत्तवान् अयि जीवचिरं किशोरन तव दासीरवशीकरोषि किं प्रदिशाम्बरमम्बुजेक्षणेदि उदितस्त्वं स्मितमेव दत्तवान् अधिरुह्य तडं कृत अंचलेः परिशुद्धाः स्वगतिः निरीक्ष्य ताः अधिरुह्य तडं कृताञ्चलेः परिशुद्धाः स्वगतिः निरीक्ष्यताः वसनानि अखिलानि अनुग्रहं वसनान्यखिलान्यनुग्रहं पुनः एवं गिरम् अभि अधाः मुधा गिरमभ्यधामुधा अधिरुह्य तडं कृताञ्चले परिशुद्धा स्वगतिर्निरीक्ष्यता वसनान्यखिलान्यनुग्रहं पुनरेवं गिरमभ्यधामुधा विदितं ननु वह मनीषितं वदितारः तु इह वदितारस्त्विह योग्यम् उत्तरं यमुनापुलिने सचन्द्रिकाः क्षणदाः इति अबलाः त्वम् ऊजिवान् इत्यबलास्त्वमूजिवान् विदितं ननु वो मनीषितं वदितारस्त्विह योग्यमुत्तरम् यमुनापुलिने सचन्द्रिका क्षणदा इत्यबलास्त्वमूजिवान् उपकर्ण्य भवन्मुख च्युतं मधुनिष्यन्ति वचः मृगीदृशः मधुनिष्यन्ति वचो मृगीदृशा प्रणयादयि वीक्ष्यते वदनाब्जं शनगैः गृहं गदाः उपकर्ण्य भवन्मुखच्युतं मधुनिष्यन्ति वचो मृगीदृशा प्रणयादयि वीक्ष्यते वदनाब्जं शनगैर्गृहं गदा इति ननु अनुगृह्य वल्लवीः इति नन्वनुगृह्य वल्लवी विपिनान्तेषु पुरेव
सञ्चरन् करुणाशिशिरो हरेहरा त्वरया मे सकल आमय आवलीं सकलामय आवलीम् इति नन्वनुगृह्य वल्लवी विपिनान्तेषु पुरेव सञ्चरन् करुणाशिशिरो हरेहरा त्वरया मे सकलामयावलीम्।